येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्या सम्प्रदायकर्तृभ्यो नमो शुद्धो मुनिभ्यो गुरुभ्यः। उपपद द्वितीया विभक्तेः अध्ययनमारब्धं। तत्रापि उभसर्वतसोः कार्याधिगुपर्यादिषु त्रिषु इति वार्तिकस्य व्याख्या बालमनोरमायां पठिता। तदनन्तरं तस्य उदाहरणानि तत्र विवेचनीयानि। उभयतः कृष्णं गोपाः इत्यारभ्य पठनीयम्। कृष्णस्य पार्श्वद्वयेऽपि इत्यर्थः। आद्यादित्वात् तसिः उभयोऽन्यत्र इति अयच् षष्ट्यर्थे द्वितीया। उभयतः इति शब्दस्य सिद्धिः कथम् इति वदति। उभ इति शब्दात् तसि प्रत्ययः कृतः, तसि न तु तसिल् इति। आद्यादिगणे ये वर्तन्ते तेभ्यः तसि प्रत्ययः भवति इति अन्यदेकं सूत्रं वर्तते, तेन तसि प्रत्ययः अत्र कृतः। अनन्तरम् उभयोऽन्यत्र इति सूत्रेण उभ इति शब्दात् तसि प्रत्यये कृतेऽपि अनेन नियमेन उभयोऽन्यत्र इति नियमेन अयच् इति भवति, तेन उभयतः इति निष्पन्नम्। उभ इति शब्दात् सर्वनामसंज्ञकात् तसि प्रत्ययः, तस्मिन् परे अयच्, अयचि ऐ इति अवशिष्टः, उभयतः इति निष्पन्नम्। तस्य योगे द्वितीया विभक्तिर्भवति इति उक्तम्। अतः कृष्णम् उभयतः गोपाः। कृष्णस्य, कृष्णम् इति द्वितीयान्तम्, उभयतः योगे आगता अत्र द्वितीया। अत्र कृष्णम् इति द्वितीयान्तस्य षष्ट्यर्थं बोधयति। कृष्णस्य पार्श्वद्वये गोपाः सन्ति इति। षष्ट्यर्थे द्वितीया, अतः एव किं वदति, षष्ट्यर्थे द्वितीया। द्वितीया विभक्तिः कस्मिन् अर्थे अस्ति? षष्ठीविभक्त्यर्थे, सामान्ये सम्बन्धे वर्तते इति। सर्वतः कृष्णं, कृष्णस्य सर्वेषु पार्श्वेषु गोपाः। सर्वतः योगे कृष्ण इति शब्दात् द्वितीया विभक्तिः कृता। तत्रापि अनेनैव वार्तिकेन द्वितीया, षष्ट्यर्थे एव द्वितीया इति उदाहरणं। तथैव उदाहरणस्य व्याख्यां दर्शयति। कृष्णस्य सर्वेषु पार्श्वेषु इति। धिक् कृष्णाभक्तं, धिक् निन्दायां कृष्णाभक्तस्य निन्दा इत्यर्थः। केचित्तु कृष्णाभक्तः निन्द्यः इत्यर्थः। प्रथमार्थे द्वितीया इत्याहुः। धिङ्मूर्ख, धिक् कृष्णाभक्तम् इति वाक्यम्। अत्र धिक् इति निन्दार्थे अव्ययं वर्तते। तेन योगे कृष्णाभक्त इति शब्दात् द्वितीया विभक्तिः कृता। अत्र वाक्यस्य अर्थनिर्णये केचन अन्यथा वदन्ति, केचन अत्र व्याख्यातारः अन्यथा वदन्ति। कः उभयोः भेदः? कृष्णाभक्तस्य निन्दा। बालमनोरमाकारः किं वदति अत्र? धिक् कृष्णाभक्तं नाम कृष्णाभक्तस्य निन्दा इत्यर्थः इति वदन्ति। अन्ये कथं वदन्ति? कृष्णाभक्तः निन्द्यः इति अर्थं बोधयन्ति। कृष्ण अभक्तः यः अस्ति सः निन्द्यः। कृष्णाभक्तः इति प्रथमा अर्थे, तत्र कृष्णाभक्तं द्वितीया विभक्तिः। कदा? निन्द्यः इति अर्थस्वीकारे। कृष्णाभक्तस्य निन्दा, धिक् इति निन्दा इत्यर्थस्वीकारे तु कृष्णाभक्तम् इति द्वितीया विभक्तिः कृष्णाभक्तस्य षष्ट्यर्थे वर्तते इति भेदः उभयोः। केचित्तु कृष्णाभक्तः निन्द्यः इत्यर्थः, प्रथमार्थे द्वितीया इत्याहुः।
धिङ्मूर्ख इत्यत्र तु निषिद्धाचरणम् इत्यध्याहार्यम्। दिङ्मूर्खम् इति अथवा दिङ्मूर्खम् इत्येव भवेत्। धिग्योगे द्वितीया भवति इत्युक्तत्वात् धिङ्मूर्खम् इति स्यात्। यथा धिक् कृष्णा भक्तम् इति द्वितीया, तथा अत्रापि धिङ्मूर्खम् इति भवेत्, परन्तु धिङ्मूर्ख इति अस्ति। किमर्थम् अत्र द्वितीया कुतो न इति प्रश्नः। समाधानं वदति निषिद्धाचरणम्। धिङ्मूर्ख निषिद्धाचरणम्। निषिद्धाचरण अनेन धिग् इत्यस्य सम्बन्धः, अतः निषिद्धाचरण इति शब्दात् द्वितीया, सः शब्दः अत्र अध्याहर्तव्यः। तेन मूर्ख इत्यत्र प्रथमा अस्ति चेदपि नास्ति क्लेशः इति एतस्य वाक्यस्य समर्थनं कृतं व्याख्यायाम्। अनन्तरम् उपर्युपरि, उपरि अधि अधः सामीप्ये इति द्विर्वचनम्। लोकस्य समीपे उपरि हरिरस्ति इत्यर्थः। लोकस्य समीपे उपरि हरिरस्ति। लोकस्य समीपे, लोकस्य उपरि हरिः, समीपे उपरि। उपरि इत्यस्य अर्थः कः? समीपे उपरि इत्यर्थः इति वदति। पूर्वं तत्र पठितम् अस्माभिः द्वित्वं केन भवति इति। उपर्यध्यदः सामीप्ये इति सूत्रेण भवति। कदा भवति द्वित्वं? यदा सामीप्यम् इत्यर्थः उच्यते तदा द्वित्वं भवति। अतः अत्र उपर्युपरि इति द्वित्वसहितं रूपं दृश्यते। कः अर्थः? सामीप्यमर्थः। कथं सामीप्यम् इति चेत् समीपे उपरि इत्यर्थः। अतः उपर्युपरि लोकं हरिः नाम लोकस्य समीपे उपरि हरिरस्ति। एवम् अध्यधि लोकस्य समीपदेशे हरिः, अधोधः लोकस्य समीपे अधः हरिः इत्येवम् अध्यधः अध्यधः अध्यधि उपर्युपरि एतेषां त्रयाणामपि अर्थः दर्शितः। अनन्तरं वार्तिकं वर्तते। अभितः परितः समया निकषा हा प्रतियोगेऽपि इति वार्तिकम्। अभितः परितः समया निकषा हा प्रतियोगेऽपि। केचन एते शब्दाः उक्ताः एतैः योगः अस्ति चेदपि द्वितीया विभक्तिर्भवति। अभितः परितः समया निकषा हा प्रति एते शब्दाः अत्र भवेयुः, तर्हि द्वितीया विभक्तिर्भवति। अभितः कृष्णं, परितः कृष्णं, ग्रामं समया, निकषा लङ्कां, हा कृष्णा भक्तम्। अभितः, अभितः योगे द्वितीया, अभितः कृष्णं। परितः, परितः योगे अपि द्वितीया भवति। अभितः इत्यस्य अर्थः भवति उभयतः। अभितः नाम अर्थः कः? उभयतः। परितः नाम कः अर्थः? सर्वतः इत्यर्थः। सर्वतः इत्यर्थः। समया नाम समीपं, निकषा इत्यस्यापि समीपम् इत्यर्थः। हा इति शोकार्थकः। एतैः योगे द्वितीया विभक्तिर्भवति। परितः कृष्णं, ग्रामं समया, ग्राम इति ग्रामस्य समीपे इत्यर्थः। ग्रामं, ग्रामशब्दात् द्वितीया, लङ्कां निकषा, लङ्का शब्दात् द्वितीया, हा कृष्णा भक्तं, कृष्णा भक्तशब्दादपि द्वितीया। अनेनैव वार्तिकेन तस्य सोच्यता इत्यर्थः। बुभुक्षितं न प्रतिभाति किञ्चित्। प्रतियोगे द्वितीयां वदति, बुभुक्षितं न प्रतिभाति किञ्चित्। प्रतियोगे बुभुक्षिता इत्यस्मात् द्वितीया इति उदाहरणानि एतस्य। व्याख्यां पश्यामः। ततोऽन्यत्रापि दृश्यते इत्यस्य प्रपञ्चोऽयम्। ततोऽन्यत्रापि दृश्यते इदं कुत्र अस्ति?
स्मरन्ति वा? अत्रैव वार्तिके पठितः प्राक् उभसर्वतसोः कार्य धिकुपर्यादिषु त्रिषु द्वितीयाम्रेडितान्तेषु ततोऽन्यत्रापि दृश्यते इति। अन्यत्रापि दृश्यते कुत्र? एतेभ्यः अन्यत्र। एतेभ्यः नाम उभयतः सर्वतः धिक् उपर्युपरि अधोदः अध्यधि एतेभ्यः अन्यत्रापि द्वितीया दृश्यते इति अन्यत्रापि दृश्यते इत्यस्य अर्थः। अन्यत्र कुत्र इति अत्र अनेन वार्तिकेन प्रपञ्चितम् इति बोधयति। पश्यन्तु, ततोऽन्यत्रापि दृश्यते इत्यस्य प्रपञ्चोऽयं। प्रपञ्चः नाम विस्तारः। कस्य विस्तारः, कस्य विवरणं वर्तते? ततोऽन्यत्रापि दृश्यते इति वार्तिके पूर्वम् उभसर्वतसोः कार्य इति वार्तिके यः विषयः उक्तः तस्यैव अभितः परितः इति वार्तिकं प्रपञ्चभूतं विवरणभूतं वर्तते इति। योगेऽपि इत्यनन्तरं द्वितीया, एतैः योगेऽपि द्वितीया इति शेषः। अभितः कृष्णं गोपाः, कृष्णस्य पार्श्वद्वयेऽपि। अभितः कृष्णं गोपाः, अत्र अभितः नाम पार्श्वद्वये इत्यर्थः। कृष्णस्य पार्श्वद्वये, अतः अत्रापि द्वितीया षष्ट्यर्थे। परितः कृष्णं, कृष्णस्य सर्वेषु पार्श्वेषु गोपाः, अत्रापि षष्ट्यर्थे द्वितीया। पर्यभिभ्यां च इति तसिल्, तसिल् इति प्रत्ययः। अभितः परितः उभयत्रापि कः प्रत्ययः? तसिल् इति प्रत्ययः। येन पर्यभिभ्यां च इति सूत्रेण। तद्धितप्रत्ययः तसिल् इति। अत्र ला इ अनयोः इत्संज्ञा, तस् इति अवशिष्टः, अतः अभितस् अभितः, परितस् परितः। ग्रामं समयानिकषा, समयानिकषा च आकारान्ते अव्यये ग्रामम् इत्यस्य प्रत्येकम् अन्वयः ग्रामस्य समीपे इत्यर्थः। निकषान्तिके समयान्तिकम् अध्ययोः इति चामरः। समयानिकषा इति च आकारान्ते अव्यये। समया आकारान्तम् अव्ययम्, निकषा आकारान्तम् अव्ययम्। अत्र ग्राम इति प्रत्येकम् अन्वयः, एकस्यैव उभयत्रापि अन्वयः द्रष्टव्यः। ग्रामं समया, ग्रामं निकषा इति अन्वयः। कः अर्थः? ग्रामं समया नाम ग्रामस्य समीपे, ग्रामं निकषा ग्रामस्य समीपे इत्येव अर्थः। निकषा अन्तिके, निकषा इत्यस्य अर्थः कः? समया इत्यस्यापि अर्थः कः इति कोशस्य वचनं प्रमाणत्वेन दर्शयति। निकषान्तिके समयान्तिकमध्ययोः। निकषा नाम अन्तिके, अन्तिके इत्यस्य सामीप्ये इत्यर्थः, सामीप्यं। समया इत्यस्यापि अन्तिकमध्ययोः, समीपम् इत्यपि अर्थः, मध्ये इत्यपि अर्थः। मध्य इत्यपि समया इति शब्दस्य अर्थः वर्तते इति अमरकोशस्य वचनं प्रमाणत्वेन दर्शयति। विलङ्घ्यलङ्कां निकषा हनिष्यति इति माघः। तत्र कवेः प्रयोगमपि दर्शयति। विलङ्घ्यलङ्कां निकषा हनिष्यति, लङ्कां निकषा हनिष्यति। निकषा समीपार्थकः शब्दः, एतेन योगे लङ्का इत्यस्मात् द्वितीया। लङ्कां निकषा हनिष्यति। हा कृष्णा भक्तं, हा इति आकारान्तम् अव्ययं खेदे। खेदः नाम दुःख इति। हा विषाद सुगार्तिषु इत्यमरः। हा इत्यस्य एते अर्थाः वर्तन्ते इति अमरकोशस्य वचनं दर्शयति। तदाह तस्य शोच्यता इत्यर्थः इति। कृष्णाभक्तः शोच्यः। कृष्णाभक्तः शोच्यः नाम यदि कृष्णस्य भक्तः नास्ति अयम्, एतस्य गतिः का वा स्यात् इति खेदः, शोच्यः, चिन्त्यः इति अर्थः। प्रतियोगम् उदाहरति बुभुक्षितम्, क्षुधार्तस्य किञ्चिदपि न स्फुरति इत्यर्थः। भादीप्तौ इह तु उपसर्गबलात् स्फुरणे वर्तते, ततः लक्षणादौ अवृत्तेः
प्रत्ययः न कर्मप्रवचनीयत्वम् एवं च कर्मप्रवचनीययुक्ते द्वितीया इत्यनेन गतार्थत्वान्न भवति। क्षुधार्थस्य किञ्चिदपि न स्फुरति, बुभुक्षितं न प्रतिभाति किञ्चित् इति वाक्यस्य अर्थः कः? यः क्षुधया आर्तः, क्षुधार्तः, तस्य बुद्धौ किमपि न स्फुरति। यथा कक्षायाम् एकवादनात् परं किमपि पाठयामः तर्हि पाठकस्य बुद्धौ अपि कियत् भवति इति न विद्मः, तथा अध्येतॄणां बुद्धौ अपि कियत् भवति इति न जानीमः खलु। एकवादनात् परं भोजनस्य समयः, अतः गन्तव्यं, भोजनं न भवेदिति छात्रावासे चिन्ता जायते, तथा तथा चिन्ता भवन्ति, अतः बुभुक्षितस्य प्रतिभाति न, किमपि न स्फुरति, यत्किञ्चित् वदति उपरिष्टादेव गच्छति इति। क्षुधार्थस्य किञ्चिदपि न स्फुरति इत्यर्थः। न स्फुरति अत्र धातुः प्रति उपसर्गपूर्वकः भा वर्तते। भा धातोः अर्थः दीप्तिः, दीप्तिः नाम प्रकाशः। प्रतिभाति इत्यस्य अर्थः स्फुरणम् इति कथमर्थः स्वीकृतः? इह तु उपसर्गबलात् स्फुरणी वर्तते। भा धातोः अर्थः यद्यपि प्रकाशः दीप्तिः इति, परन्तु अत्र उपसर्गबलात् प्रतिभाति नाम स्फुरति इत्यर्थः। ततः लक्षणादौ आवृत्तेः प्रत्ययः न कर्मप्रवचनीयत्वम् एषः अग्रिमेण प्रसङ्गेन सम्बद्धः। अनन्तरं वयं पठिष्यामः कर्मप्रवचनीयसंज्ञाविशिष्टान् कांश्चन शब्दान्। तेषु प्रतिरपि अस्ति। प्रति इत्यस्यापि कर्मप्रवचनीयसंज्ञा भवति, परन्तु सर्वदा न, तदा कस्मिंश्चित् विशिष्टे अर्थे एव कर्मप्रवचनीयसंज्ञा। ते के अर्थाः इति तत्र वदति। लक्षणेत्थम्भूताख्यानभागवीप्सासु प्रतिपर्यनवः इति सूत्रं। लक्षण इत्थम्भूताख्यान भाग वीप्सा एतेषु चतुर्षु अर्थेषु विद्यमानस्य प्रति इत्यस्य प्रति परि अनु एतेषां त्रयाणां कर्मप्रवचनीयम् इति नामधेयं भवति। अत्र यद्वाक्यं दत्तं तस्मिन् वाक्ये प्रति इत्यस्य तु लक्षणार्थो वा एवं इत्थम्भूताख्यानरूपार्थो वा भागः इत्यर्थो वा वीप्सा इत्यर्थो वा नास्ति इति बोधयति। लक्षणं नाम किम्, इत्थम्भूताख्यानं नाम किं, वीप्सा नाम का इति एतान् अंशान् वयम् अग्रे अनुपदं पठिष्यामः। अतः अत्र चिन्ता न कार्या। लक्षणादौ आवृत्तेः एतस्याः पङ्क्तेः अर्थं वयं सम्प्रति आलोचयामः। लक्षणादौ आवृत्तेः प्रत्ययः न कर्मप्रवचनीयत्वम्। लक्षणादौ आवृत्तेः नाम लक्षणादिषु अर्थेषु अविद्यमानत्वात् प्रति इत्यस्य कर्मप्रवचनीयत्वं नास्ति। अतः कर्मप्रवचनीययुक्ते द्वितीया इति सूत्रेणैव द्वितीया सिद्धा चेत् वार्तिके प्रतिग्रहणं किमर्थम् इति शङ्का न कार्या इति एतस्य अभिप्रायः। कदाचिदेवम् अग्रे सूत्रं दृष्ट्वा, अथवा वयं तु कौमुदीक्रमेण पठामः, अतः वार्तिकमपि पूर्वं ज्ञास्यामः, तदनन्तरं एतत् कर्मप्रवचनीयसंज्ञां पठित्वा तत्र द्वितीया भवति इति जानीमः, परन्तु अत्र तथा नास्ति। कुतः? कौमुद्यां तु क्रमः भिन्नः। सामान्यतया एवं प्रश्नः किमर्थमागतः इति चेत् अष्टाध्यायीक्रमेण पश्यामश्चेत् सूत्रे आदौ एव प्रति इति एतस्मिन् अर्थे विद्यमानस्य प्रत्ययः कर्मप्रवचनीयसंज्ञा भवति इति ज्ञास्यामः। अतः शङ्का तस्मिन् क्रमे उदेति एतस्य भावः। यदि प्रति इत्यस्य कर्मप्रवचनीयत्वादेव कर्मप्रवचनीययुक्ते द्वितीया इति द्वितीया सिद्धा, तर्हि अस्मिन् वार्तिके प्रत्ययः ग्रहणं किमर्थम् इति प्रश्नः। समाधानं किं?
अत्र लक्षणादिषु अर्थेषु अविद्यमानत्वात् प्रत्यये कर्मप्रवचनीयत्वमेव नास्ति। कर्मप्रवचनीयत्वाभावे द्वितीयापि न सिद्ध्यति, अतः प्रतिग्रहणं सार्थकम् इति। प्रत्ययेन कर्मप्रवचनीयत्वम् एवं च कर्मप्रवचनीययुक्ते द्वितीया इत्यनेन गतार्थत्वं न भवति। अतः कर्मप्रवचनीययुक्ते द्वितीया इति सूत्रेण अत्र द्वितीया सिद्धा इति एतस्य पुनः अपेक्षा नास्ति इति कथनम् अयुक्तम्। अनन्तरम् अन्तरान्तरेण युक्ते द्वितीया इति सूत्रम्। किं सूत्रम्? अन्तरान्तरेण युक्ते द्वितीया। उपपदद्वितीया एव इयमपि अन्तरा अन्तरेण अनयोः योगे द्वितीया विभक्तिर्भवति इति अस्य सूत्रस्य अर्थः। अन्तरान्तरेण युक्ते इति सूत्रस्य अर्थः कः? अन्तरा अन्तरेण अनयोः योगे द्वितीया विभक्तिर्भवति इति। इयमपि उपपदविभक्तिर्वर्तते। आभ्यां योगे द्वितीया स्यात् अन्तरा त्वां मां हरिः अन्तरेण हरिं न सुखम्। अत्र कश्चन विषयः वक्तव्यः, अनन्तरं प्रायः व्याख्यायां स्यात्। अस्ति व्याख्यायामिदं, व्याख्यायामेव साक्षात् पठामः। पश्यन्तु। अन्तरान्तरेण युक्ते, अन्तरा इति आकारान्तम् अव्ययं न तु टाबन्तम्, अन्तरेण इत्यपि अव्ययमेव न तु तृतीयान्तम् इति भाष्ये स्थितम्। अन्तरा अन्तरेण इति अनयोः योगे द्वितीया भवति इति वदति। अन्तरा इति यः शब्दः सः अन्तर इति अकारान्तात् टापि निष्पन्नः कश्चन अन्तरा शब्दः अपि वर्तते। एकः आकारान्तः अव्ययसंज्ञकः अन्तरा इति शब्दः अपि वर्तते। तथा अन्तरा इति शब्दात् तृतीया विभक्तौ अन्तरेण इति निष्पन्नं रूपमेकम्, एवम् अन्तरेण इति अकारान्तमेकम् अव्ययम् अव्ययसंज्ञकम् एकम् इति द्विधा अपि वर्तते। नाम एकस्य अव्ययत्वम् अपरस्य लक्षणेन सिद्धम्। टाप्रत्यये कृते सिद्धम्, एवं तृतीया विभक्ति प्रत्ययेन निष्पन्नम् इति एकं तु अव्ययम्, अन्यत्तु टाबन्तं तृतीयान्तम् इति द्विधा अस्ति। तर्हि अत्र अन्तरा अन्तरेण अनयोः अव्ययसंज्ञा विशिष्टयोः ग्रहणं वा, नाम आभ्याम् अन्तरा अन्तरेण इत्याभ्यां शब्दाभ्याम् अव्ययसंज्ञकयोः ग्रहणम् अथवा टाबन्ततृतीयान्तयोः ग्रहणम् इति कश्चन विचारः भाष्ये वर्तते। समाधानं तत्र किमुक्तं नाम अव्ययसंज्ञकयोः एव ग्रहणम् इति। अतः तदेव अत्र साक्षात् दर्शयति व्याख्याता। किम्? अन्तरा इति आकारान्तम् अव्ययं न तु टाबन्तम्। अन्तरा इति आकारान्तम् अव्ययमेव ग्राह्यं, न तु टाप् प्रत्यये कृते निष्पन्नम् अन्तरा इति टाबन्तम्। एवम् अन्तरेण इत्यपि अव्ययमेव न तु तृतीयान्तम्। अन्तरेण इत्यपि तृतीयान्तस्य, यथा रामेण तथा अन्तरेण इति तृतीयान्तम् अस्ति, परन्तु अस्य तृतीयान्तस्य ग्रहणं न, अनेन अन्तरेण इति शब्देन तृतीयान्तस्य ग्रहणं न, अपि तु अव्ययसंज्ञकस्यैव अन्तरेण इत्यस्य ग्रहणम्। अत्र एवम् एव ग्रहणम् इति कथने मानं किं, प्रमाणं किम् इति बोधयति भाष्ये स्थितम्। एवमेव महाभाष्ये विद्यमानं, भाष्ये तथैव गृहीतम्। अतः अन्तरा त्वां मां हरिः, उदाहरणम् अन्तरा त्वां मां हरिः। अन्तरा नाम कः अर्थः इति अग्रे वदति। तव च मम च मध्ये हरिः अन्तरा मध्ये इत्यमरः। अन्तरा शब्दस्य अर्थः कः? मध्ये इत्यर्थः। अतः त्वां माम् अन्तरा हरिः, कः अर्थः एतस्य? तव
मम च मध्ये हरिः अस्ति इति अर्थः। अत्र त्वां युष्मद् शब्दादपि अस्मद् शब्दादपि उभाभ्यामपि द्वितीया कृता। त्वां माम् अन्तरा हरिः। अन्तरेण हरिम्, अन्तरेण हरिम्। अत्र अन्तरेण इत्यस्य अर्थः कः इति अनन्तरं दर्शयति। आदौ एव अन्तरेण हरिम् इत्यस्य व्याख्यां बोधयति। हरेर्वर्जने सुखं नास्ति इत्यर्थः। अन्तरेण हरिं न सुखम् इति वा? अन्तरेण हरिं न सुखम् इति वाक्यं। तस्य कः अर्थः? अन्तरेण नाम विना, वर्जयित्वा इति। हरेः वर्जने सुखं नास्ति, अन्तरेण हरिं न सुखम्। अनेन कः अर्थः ग्राह्यः? हरेः वर्जने सुखं नास्ति, हरिं वर्जयित्वा संसारे सुखं नास्ति। हरिना सहैव सुखं वर्तते, न तु संसारेण इति एतस्य भावः भवतु। अन्तरेण इति शब्दस्य अर्थः वर्जनमिति कथम् इति बोधयति। पृथग्विनान्तरेण ऋते हिरुङ्नाना च वर्जने पृथक् विना न, पृथक् विना अन्तरेण ऋते हिरुक् नाना एते ये वर्तन्ते अव्ययसंज्ञकाः, एते सर्वेपि वर्जनार्थकाः इति अमरकोशस्य वचनम्। किमनयोः अन्तरेण गतेन इत्यत्र तु अन्तरशब्दः विशेषवाची, अनयोः विशेषेण ज्ञातेन इत्यर्थः। अत्र अन्तरेण इत्यस्य तृतीयान्तत्वात् अव्ययत्वाभावात् तद्योगे न तद्योगे द्वितीया। किमनयोः अन्तरेण गतेन, अनयोः अन्तरेण गतेन इत्येकं वाक्यम्। अस्मिन्नपि वाक्ये वयम् अन्तरेण इति शब्दं पश्यामः, परन्तु अनयोः इति षष्ठीद्विवचनं पश्यामः। अत्रापि द्वितीया स्यात्, अनयोः इति कथं षष्ठी इति आशङ्का। अतः तस्य समाधानं वदति, अन्तरशब्दः विशेषवाची। अत्र अन्तर इति शब्दः न तु अन्तरेण इति अव्ययम्, विशेषवाची वर्तते, अनयोः विशेषेण ज्ञातेन इत्यर्थः। अत्र विशेषवाचकः अन्तरशब्दः। अन्तरेण इत्यस्य तृतीयान्तत्वात् अव्ययत्वाभावात् न तद्योगे द्वितीया। अत्र यः अन्तर इति शब्दः सः अन्तरेण इति अव्ययसंज्ञकः न, अयं तु सामान्यः शब्दः। तस्य तृतीया विभक्तौ निष्पन्नम् अन्तरेण इति रूपम्, अतः तद्योगे तु द्वितीया विभक्तिर्न भवति। नन्वेवं सति हलोऽनन्तरा संयोगः इत्यत्र द्वयोश्चैव अन्तरा कश्चिदिति भाष्यप्रयोगः कथम् इति शङ्क्यम्। मध्यत्वनिमित्तमवधित्वं हि ययोः निर्णीतं तत्र द्वितीया, ययोस्तु न तन्निर्णयः तत्र सम्बन्धसामान्ये षष्ट्यैव भवति युक्तग्रहणादिति कैयटः। अत्र कश्चन विचारः कः? हलोऽनन्तराः संयोगः इति एकं सूत्रं, संयोगसंज्ञाविधायकं सूत्रं। द्वयोः हलोः हल्वर्णयोः व्यवधानम् अन्तरा व्यवधानम् अनन्तरा अव्यवधानं यदि अस्ति तर्हि संयोगसंज्ञा भवति इति वदति। तस्मिन् सूत्रे भाष्ये द्वयोश्चैवान्तरा कश्चित्, द्वयोः चैव अन्तरा इति प्रयोगः अस्ति। अस्मिन् प्रयोगे विचारः क्रियते। अन्तरा इति शब्दप्रयोगे अन्तरा इति मध्ये अन्तरा इति अव्ययस्यैव प्रयोगः कृतः। अत्र द्वयोश्चैवान्तरा इति वाक्ये अन्तरा प्रयोगे द्वयोः इति द्वि इति शब्दात् षष्ठीविभक्तिः कथम् इति शङ्का। भाष्यप्रयोगः कथम् इति शङ्क्यम्। मध्यत्वनिमित्तम् अवधित्वं हि ययोः निर्णीतं तत्र द्वितीया, ययोस्तु न तन्निर्णयः तत्र सम्बन्धसामान्ये षष्ठ्यैव इति सिद्धान्तं बोधयति। कः सिद्धान्तः?
मध्यत्वनिमित्तम् अवधित्वम् मध्यत्वनिमित्तम् अवधित्वं नाम तवापेक्षया ममापेक्षया मध्ये अस्ति अयं हरिः इति अत्र मध्यत्वं यदुक्तं तत् अवधित्वेन उभयोः युष्मदस्मदोः अवधित्वेन विवक्षा कृता मध्यत्वनिमित्तम् अवधित्वं मध्ये अस्ति कम् अपेक्षया कस्यापेक्षया मध्यत्वं तवापेक्षया ममापेक्षया अतः मध्यत्वनिर्णये उभयोः अवधित्वं वर्तते अतः तत्र द्वितीया विभक्तिः यदा तु तथा निर्णयः नास्ति सामान्यतया मध्यत्वं वदन्ति तत्र तु द्वितीया विभक्तिर्न षष्ठी भवति सम्बन्धसामान्ये तत्र षष्ठी इति अवगतं वा त्वां मां च अन्तरा हरिः नाम तव ममापेक्षया मध्ये हरिरस्ति इति हरेः मध्यत्वं युष्मदस्मन्निर्णीतं नाम उभयोः अवधित्वेन निर्णीतं मध्यत्वं कृष्णे अस्ति तथा अत्र प्रयोगः न कृतः द्वयोश्चैवान्तरा कश्चिदिति वाक्ये अन्तरा इति शब्दः केवलं मध्यार्थकः बोधितः तत्र तु अवधित्वेन कयोश्चित् निर्णयः न कृतः अतः तत्र सम्बन्धे सामान्ये षष्ठी विभक्तिः इति कैयटेन उक्तम् कथम् एतावान् अर्थः आगतः सूत्रे युक्तग्रहणात् आगतः अन्तरान्तरेण युक्ते द्वितीय अन्तरान्तरेण युक्ते युक्तशब्दग्रहणात् एवं यत्र निर्णयः वर्तते तत्रैव द्वितीया इत्यर्थः भवति इति कैयटस्य व्याख्या अनन्तरं कर्मप्रवचनीयाः इत्यधिकृत्य प्राग्रीश्वरान्निपाताः इति पर्यन्तम् इति बोध्यम् कर्मप्रवचनीयाः इति अधिकारसूत्रमिदम् एतस्य विवरणं बालमनोरमायां वा कौमुद्यां वा नास्ति कर्मप्रवचनीयाः इति अधिकारः प्रथमे अध्याये चतुर्थे पादे अस्ति इतः आरभ्य ये उक्ताः तेषां सर्वेषामपि कर्मप्रवचनीया इति संज्ञा भवति इति एतस्य सामान्यः अर्थः एतस्य विशिष्टार्थं वयं पुनः श्वः पठिष्यामः।